गृहात् गन्धद्वारां तुलादर्शां नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां त्वामिहोमत्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्तमेन प्रजाभूता मयि सम्भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपःसृजन्तु सिद्धानि चक्री तव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यज्ञरिणीं यष्टिं पिङ्गलां पद्ममालिनीम्